श्री अङ्गारक अष्टोत्तरशतनामावळी ॐ महिसुताय नमः ॐ महाभागाय महा नमः ॐ मङ्गलाय नमः ॐ मङ्गलप्रदाय नमः ॐ महावीराय महा नमः ॐ महाशूराय महा नमः ॐ महाबलपराक्रमाय महा नमः ॐ महारौद्राय महा नमः महा, ॐ महाभद्राय नमः ॐ महनीयाय नमः ॐ दयाकराय नमः ॐ मानदाय नमः ॐ अमर्षणाय नमः ॐ क्रूराय नमः ॐ तापपापवर्जिताय नमः ॐ सुप्रतीताय नमः ॐ सुतां राक्षाय नमः ॐ सुब्रह्मण्याय नमः ॐ सुखप्रदाय नमः ॐ वक्रस्तम्भादिगमनाय नमः ॐ वरेण्याय नमः ॐ वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्राय नमः ॐ विरूपाक्षाय नमः ॐ विदूरस्थाय नमः ॐ विभावसवे नमः ॐ नक्षत्रसञ्चारिणे नमः ॐ क्षत्रपाय नमः ॐ क्षात्रवर्जिताय नमः ॐ क्षयवृद्धिविनिर्मुक्ताय नमः ॐ क्षमायुक्ताय नमः ॐ विचक्षणाय नमः ॐ अक्षीणफलदाय नमः ॐ चक्षुगोचराय नमः ॐ शुभलक्षणाय नमः ॐ वीतभयाय नमः ॐ उज्ज्वलाय नमः ॐ विश्रकारणाय नमः ॐ नक्षत्रराशिसञ्चाराय नमः ॐ नानाभयनिङ्कृताय नमः ॐ कमनीयाय नमः ॐ दयासाराय नमः ॐ कनत्कनकभूषाय नमः ॐ भयज्ञाय नमः ॐ भव्यपलदाय नमः ॐ भक्ताभयवरदाय नमः ॐ शत्रुहन्त्रे नमः ॐ शमोपेताय नमः ॐ शरणागतपोषणाय नमः ॐ साहसाय नमः ॐ सद्गुणाक्षाय नमः ॐ साधुवे नमः ॐ समरदुर्जयाय नमः ॐ दुष्टदूराय नमः ॐ शिष्टपूज्याय नमः ॐ सर्वकष्टनिवारकाय नमः ॐ दुःखभञ्जकाय नमः ॐ दुर्धराय नमः ॐ हरये नमः ॐ दुःस्वप्नहन्त्रे नमः ॐ दुर्दर्शाय नमः ॐ दुष्टगर्वविमोचकाय नमः ॐ भरद्वाजकुलोद्भवाय नमः ॐ भूसुताय नमः ॐ भव्यभूषणाय नमः ॐ रक्ताम्बराय नमः ॐ रक्तवपुषे नमः ॐ भक्तपालनतत्पराय नमः ॐ चतुर्भुजाय नमः ॐ गदाधारिणे नमः ॐ मेषवाहनाय नमः ॐ अमिताशनाय नमः ॐ शक्तिशूलधराय नमः ॐ शक्ताय नमः ॐ शस्त्रविद्याविशारदाय नमः ॐ तार्किकाय नमः ॐ तामसाधाराय नमः ॐ तपस्विने नमः ॐ ताम्रलोचनाय नमः ॐ तप्तकाञ्चनसङ्काशाय नमः ॐ रक्तकिञ्जल्कसन्निभाय नमः ॐ गोत्रादिदेवाय नमः ॐ गोमध्यचराय नमः ॐ गुणविभूषणाय नमः ॐ असृजे नमः ॐ अङ्गारकाय नमः ॐ आवन्तीदेशाधीशाय नमः ॐ जनार्दनाय नमः ॐ सूर्ययाम्यप्रदेशस्थाय नमः ॐ यमनाय नमः ॐ याम्य दिग्मुखाय नमः ं त्रिकोणमण्डलगताय नमः ॐ त्रिदशाधिपसन्नुताय नमः ॐ शुचये नमः ॐ शुचिकराय नमः ॐ शूराय नमः ॐ शुचिवश्याय नमः ॐ शुभावहाय नमः ॐ मेषवृश्चिकराशीषाय नमः ॐ मेधाविने नमः ॐ मितभाषणाय नमः ॐ सुखप्रदाय नमः ॐ सुरूपाक्षाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः ॐ श्रीमते नमः ॐ अङ्गारकाय नमः इति श्रीमङ्गल अथवा अङ्गारक अष्टोत्तरशतनामावली सम्पूर्णम्